नित्यमेव च भावात् अपि च अणवः प्रवृत्तिस्वभावाः वा निवृत्तिस्वभावाः वा उभयस्वभावाः वा अनुभयस्वभावाः वा अभ्युपगम्यन्ते। अभ्युगम्येरन् इत्यस्ति वास्तु अत्र अभ्युपगम्यन्ते इत्यस्ति गत्यन्तराभावात् इति। गत्यन्तराभावात् नाम चत्वार एव कल्पाः सम्भवन्ति। अणवः प्रवृत्तिस्वभावाः, प्रवृत्तिरेव स्वभावः, अथवा निवृत्तिरेव स्वभावः, अथवा उभयस्वभावः, अथवा अनुभयस्वभावः। इतः अन्यः पक्षः न सम्भवति। चतुर्धापि नोपपद्यते इति खण्डनं। प्रवृत्तिस्वभावत्वे नित्यमेव प्रवृत्तेर्भावात् प्रलयाभावप्रसङ्गः। सर्वदा प्रवृत्तिरेव स्यात् नाम संयोगादिद्वारा कार्योत्पत्तिरेव स्यात् इति कृत्वा प्रलयो न स्यात्। निवृत्तिस्वभावत्वेपि नित्यमेव निवृत्तेर्सर्गाभावप्रसङ्गः। एवम् एवं नाम परमाणोः स्वभाव एव क्रिया इति। तत्र संयोगकारणीभूता क्रिया किञ्चित् निमित्तान्तरप्रयुक्ता न, किन्तु स्वभावभूता तस्य परमाणोः इति पक्षः। तर्हि किं प्रवृत्तिः स्वभावो वा अथवा निवृत्तिः स्वभावो वा इत्येवं विकल्प्य दूषणं क्रियते। निवृत्तिस्वभावत्वेपि नित्यमेव निवृत्तेः सर्गाभावप्रसङ्गः। एवञ्च प्रवृत्तिर्वा निवृत्तिर्वा स्वभाव इति न वक्तव्यं। कस्यचित् जडस्य यदि स्वभावः कल्प्यते तर्हि बहु आलोचनीयमस्ति। यतः अन्य चेतनस्य चेत् क्लेशो नास्ति, सः विवेचनं कृत्वा चेतनस्य कोऽपि स्वभावो नास्ति वस्तुगत्या। चेतनस्य स्वभावे एव नास्ति, ज्ञायते वा? चेतनस्य स्वभावो वर्तते वा? न वर्तते। तदस्तु तत् श्रुतिसिद्धस्वभावः, तत् स्वरूपं सत्यं तथैव अस्तु। आनन्दस्वरूपत्वम् इत्येव वक्तव्यं, तद् आच्छादितम् ईषदीषन् मध्ये मध्ये प्रकाशते। अन्यत् सर्वम् अस्माभिः यः स्वभावः मम अयं स्वभावः इत्युच्यते खलु, तत् न स्वभावो न। यदि स्वभावः तर्हि परिवर्तयितुं नैव शक्यते, तर्हि शास्त्रं व्यर्थं स्यात्। मम कोपः स्वभावः इत्युक्ते केनचित् अध्यासेन प्रायेण सा वासना अधिका वर्तते इत्येव अवगन्तव्यम्। एवं तत् अन्यथा विवेकेनापि उपयोगो नास्ति इति भविष्यति खलु। स्वभाव एव, यदि स्वभाव एव तद् लौकिकव्यवहारेण स्वभावः इत्युच्यते, शास्त्रानुसारेण न। कस्यापि कोऽपि स्वभावो नास्ति। एते सर्वे सांसारिकाः धर्माः ये दृश्यन्ते तेषु एकोऽपि न स्वभावः, एकोऽपि न स्वभावः। अतः तत् किं भवति, वासना इति तु भवति। काचित् प्रबला वासना यद्यस्ति तर्हि तदनुसारेण सः विशेषः प्राधान्येन दृश्यते। दुःखं स्वभावः, झटिति कश्चित् दुःखी भवति, झटिति दुःखी भवति, एवं कश्चित् दृश्यते, झटिति सुखी भवति इति दृश्यते। एवं वासनाविशेषेण तथा स्यात्। वासना इत्युक्ते जन्मान्तरानुभवजन्यः संस्कारः खलु। सः यदा प्रबलो भवति तर्हि तदनुसारेण प्रवर्तते लोकः, तावदेव। विवेकेन वारयितुं न शक्यते वा? शक्यते चेत् सः न स्वभावः। स्वभावस्य किं स्वभावस्य कः स्वभावः? स्वभावो दुरतिक्रमः इत्युच्यते खलु। दुरतिक्रमत्वमेव स्वभावः। दुरतिक्रमत्वं यस्य स एव स्वभावः इति वक्तव्यम्। एते सर्वे न दुरतिक्रमाः इति। परन्तु जडस्य विषये स्वभावः इति भवति। जडस्य इदानीं पश्यन्तु, स्थितिः स्वभावः इति वक्तुं शक्यते। कारणान्तरं यदि निमित्तान्तरं यदि नास्ति तर्हि जडं यत्र तिष्ठति तत्रैव तिष्ठति, ततः अन्यत्र न गच्छति इति कस्यचित् स्वभावः। एवं रीत्या वर्तते। अत्र तर्हि प्रवृत्तिरेव स्वभावः, निवृत्तिरेव स्वभावः इत्युक्ते तत् वारयितुं न शक्यते इति भविष्यति। निमित्तम् अपेक्ष्य परिवर्तते चेत् सः स्वभावो न इत्येव। इदानीं
कदाचित् एवमपि भवति निमित्तं यदि न भवति तर्हि तथैव इत्युक्तेपि स्वभावः इति कथञ्चित् वक्तुं शक्यते ज्ञायते खलु निमित्तम् अपेक्ष्य परन्तु तथा न वक्तव्यम् इत्येव भाति निमित्तम् अपेक्ष्य अपि एवमेवं असति प्रतिबन्धके अत्र किं भवति परमाणु अनुभयस्वभावत्वमिति पक्षयोः भाष्यकारैः स्वीक्रियते इदानीम् एवं समीचीनं समीचीनं एतदर्थमेव मया आगतं तदर्थमेव उद्यमः कृतः द्वयोर्मध्ये एकं स्वभावं स्वीकुर्मः तर्हि सर्वदा प्रवृत्तिरेव स्वभावश्चेत् सर्वदा प्रवृत्तिः स्यात् इति पृष्टे न प्रतिबन्धो वर्तते अतः यदा प्रतिबन्धः तदानीं न प्रवर्तते इति कल्पयामः इत्युक्ते सम्यक् इति भाति परन्तु किं भविष्यति विनिगमनाविरहः आपाद्यते निवृत्तिरेव स्वभावः इत्यस्तु निवृत्तिरेव स्वभावः निवृत्तौ प्रतिबन्धे जाते प्रवर्तते इत्यस्तु किं विनिगमकं किमपि विनिगमकं नास्ति अयं क्लेशः तस्मात् अगत्य अनुभयस्वभावत्वम् इति वक्तव्यं प्रवृत्तिरपि स्वभावो न निवृत्तिरपि स्वभावो न इति वक्तव्यम् उभयात्मकत्वे विरोधः प्रवृत्तिनिवृत्त्युभयस्वभावत्वम् इति उच्यते चेत् विरोधः तस्मात् विरोधपरिहाराय किं कर्तव्यं अनुभयस्वरूप स्वभावत्वम् इति वक्तव्यम् उभयमपि तस्य स्वभावो न इति तदा विरोधो नास्ति तत्र मायायाः सदसद्विलक्षणत्वम् इति वदामः खलु अथवा सदसद्विलक्षणत्वं मिथ्यात्वम् इति वदामः सदसदात्मकत्वम् इत्युक्ते विरोधः परन्तु सदसद्विलक्षणत्वम् इत्युक्ते विरोधो नास्ति सद्रूपत्वमपि नास्ति असद्रूपत्वमपि नास्ति इत्युक्ते विरोधो नास्ति सदसदुभयात्मकत्वम् इत्युक्ते विरोधो वर्तते अतः उभयमपि परित्यज्यते चेत् विरोधो नास्ति तद्वत् अनुभयस्वभावत्वं स्वीकुर्मः कस्य न कल्प्यते चेत् उच्यते अस्य स्वभावः सः इति कल्प्यते चेत् कल्पनीयमिति न कल्प्यते चेत् तथा कल्पनीयं तदानीं सर्वदा प्रवृत्तिः स्यात् प्रतिबन्धवशात् न भवति इति उच्यते चेत् तर्हि निवृत्तिरेव भवतु तद् अन्यत् निमित्तम् आगच्छेत् खलु स्वभावः इति कृत्वा प्रतिबन्धकं न भवति इति नास्ति अस्माकम् आनन्दः स्वभावः अस्माकम् आनन्दः स्वभावः परन्तु अविद्यावरणवशात् न स्फुरति संसारदशायाम् अचेतनस्यापि सम्भवति अचेतनस्यापि तथा प्रतिबन्धकवशात् कार्यं न करोति इति सर्वत्र सम्भवति तत्र क्लेशो नास्ति परन्तु तदानीं विनिगमनाविरहः एव अन्य कोऽपि दोषो नास्ति तर्हि अनुभयस्वभावत्वं वक्तव्यम् अनुभयस्वभावत्वे तु तर्हि किं कर्तव्यं प्रवृत्तिरपि स्वभावो न निवृत्तिरपि न तर्हि कदा प्रवृत्तिः कदा निवृत्तिः इत्यत्र नियामकम् अन्यदेव इति वक्तव्यम् अनुभयस्वभावत्वे तु निमित्तवशात् प्रवृत्तिनिवृत्त्योरभ्युपगम्यमानयोः निमित्तवशात् प्रवृत्तिः एवं निमित्तवशादेव निवृत्तिः इति वक्तव्यं तदानीं किं निमित्तम् अदृष्टादेर्निमित्तस्य अदृष्टमेव निमित्तं न अचेतनस्य अदृष्टम् अचेतनस्य प्रवृत्तौ निमित्तम् इति परम्परासम्बन्धेन भवतु इति उच्यमाने सत्यपि अदृष्टं प्रलयकालेपि अस्ति सर्वदा अस्ति तर्हि प्रलयकालेपि अदृष्टस्य सत्वात् अदृष्टपद आत्मसंयोगस्य सत्वात् अदृष्टविशेषे एव अस्ति प्रलयकालेपि यद् अदृष्टं कार्योत्पत्त्यर्थम् उपकरोति तदेव अदृष्टं प्रलयकाले वर्तते यदा तत्पूर्वमेव पृष्टम् उक्तम् अपक्वं पक्वम् इत्यादीनां कदा तत् पक्वं भवति चेतननियन्त्रणं विना सर्वज्ञचेतननियन्त्रितत्वं विना न सङ्गच्छते सर्वज्ञचेतननियन्त्रितत्वं विना न सङ्गच्छते इत्येव सर्वज्ञचेतनः मयापि अङ्गीक्रियते भोः इति एतावता न उद्घाटितं किमर्थं न उद्घाटितम् इत्युक्ते वस्तुगत्या तथा अस्ति परन्तु दृष्टानुसारिणी कल्पना न मया तद् आरम्भात् सूच्यमानमस्ति दृष्टानुसारिणी कल्पना कियद्दूरं त्वया क्रियते इति त्वया परीक्षणीयम् एतदर्थम् इदं भाष्यं तावदेव यदि क्वचित् तत्र दृष्टानुसारिणी कल्पना त्यज्यते तर्हि मयापि त्यज्यते इति तदर्थमेव अयं वादः अनुभयस्वरूपत्वे तु निमित्तवशात् प्रवृत्तिनिवृत्त्योरभ्युपगम्यमानयोः
अदृष्टादेर्निमित्तस्य नित्यसन्निधानान् नित्यप्रवृत्तिप्रसङ्गात् अतन्त्रत्वेपि अदृष्टादेः नित्य अप्रवृत्तिप्रसङ्गात् अदृष्टादेः अतन्त्रत्वे अप्रयोजकत्वे यदि अदृष्टं तत्र प्रयोजकं न इति उच्यते तर्हि नित्यम् अप्रवृत्तिः स्यात्। तस्मात् अप्यनुपपन्नः परमाणुकारणवादः इति। रूपादिमत्वाच्च विपर्यो दर्शनात् सावयवानां द्रव्याणाम् अवयवशो विभज्यमानानां यतः परो विभागो न संभवति ते चतुर्विधाः रूपादिमन्तः परमाणवः चतुर्विधस्य रूपादिमतः भूतभौतिकस्य आरम्भकाः नित्याश्चेति यद्वैशेषिकाः अभ्युपगच्छन्ति स तेषाम् अभ्युपगमो निरालम्बन एव इति। तत्र सूत्रं पश्यतु। रूपादिमत्वाच्च विपर्ययः अभ्युपगमविपर्ययः वैशेषिकाणां यः सिद्धान्तः तस्य भङ्गः स्यात् इति। विपर्ययो भवेत् कुतः तथा लोके दर्शनात् इति। रूपादिमत्वं यदा अङ्गीक्रियते तदा नित्यत्वादीनां भङ्गो भवति इति आपादनं क्रियते। कथम् इति अस्माकं सामान्यतः न अवगन्तुं शक्यते, परन्तु पश्यामः। भाष्यं पश्यतु। सावयवानां द्रव्याणाम् अवयवशो विभज्यमानानां यतः परो विभागो न संभवति परमाणुपर्यन्तमेव विभागः ते परमाणवः चतुर्विधाः रूपादिमन्तः परमाणवः चतुर्विधस्य रूपादिमतः भूतभौतिकस्य आरम्भकाः सम्यक् नित्याश्च इति यद्वैशेषिकाः अभ्युपगच्छन्ति स तेषाम् अभ्युपगमः तेषां पक्षः निरालम्बन एव। कुतः? यतः रूपादिमत्वात् परमाणूनाम् अणुत्वनित्यत्वविपर्ययः प्रसज्येत। अणुत्वं नित्यत्वं च नष्टं स्यात् यदि रूपादिमत्वं स्वीक्रियते परमाणुषु। रूपादिमत्वम् अवश्यम् अगत्या स्वीकर्तव्यं। परमाणुषु रूपं यदि न स्यात् तर्हि तदा आरब्धे द्रव्ये रूपं न स्यात्, कुत्रापि रूपं न स्यात्। तर्हि अवश्यं परमाणुषु रूपादिमत्वं स्वीकर्तव्यं। तदा अनित्यत्वं स्यात्, भङ्गश्च स्यात् इत्युच्यमाने झटिति नावगम्यते खलु तस्य कः सम्बन्धः इति। इदमपि एवमेव कोऽपि प्रयोज्यप्रयोजकभावो वर्तते इति न चिन्त्यताम्। लोके तथा दृष्टं तदादाय आपाद्यते। पश्यतु यतोहि रूपादिमत्वात् परमाणूनाम् अणुत्वनित्यत्वविपर्ययः प्रसज्येत। परमकारणापेक्षया स्थूलत्वम् अनित्यत्वं च तेषाम् अभिप्रेतविपरीतम् आपद्येत इत्यर्थः। परमकारणापेक्षया स्थूलत्वम् अनित्यत्वं च लोके कथं दृष्टं? लोके यथा दृष्टं तथा खलु युक्तिवादिभिः कल्पनीयं। ये युक्तिवादिनः युक्तिमादाय शास्त्रं योजयन्ति तैः तथैव खलु कल्पनीयं। तर्हि लोके कथं दृष्टम् इत्युक्ते यत्किञ्चित् कार्यं स्वकारणापेक्षया स्थूलम् अनित्यं च भवति। यत्किमपि कार्यं यद्यत् कार्यत्ववत् तत्सर्वं स्वकारणापेक्षया स्थूलम् अनित्यं च दृश्यते। द्रव्यविषये चिन्तयतु। कपालापेक्षया घटः स्थूलः, तन्तुपेक्षया पटः स्थूलः, अनित्यश्च इत्युक्ते पटे नष्टेपि तन्तुस्तिष्ठति, घटे नष्टेपि कपालं तिष्ठति इत्येवं रीत्या चिरस्थायित्वम् आपेक्षिकम् अनित्यत्वं नित्यत्वं च आलोचनीयं। कार्यापेक्षया कारणस्य अधिककालस्थायित्वं वर्तते इति कृत्वा एवं लोके दृष्टं खलु सर्वैरङ्गीकर्तव्यं। तर्हि परमकारणापेक्षया स्वकारणापेक्षया स्थूलत्वम् अनित्यत्वं च कार्यस्य दृष्टं। तर्हि यत् परमकारणमिति भवता उच्यते तस्यापि परमकारणस्य परमाणोः परमकारणमिति शब्दः मास्तु इदानीं परमाणोरपि स्वकारणापेक्षया स्थूलत्वम् अनित्यत्वं च स्यात् इत्यापत्तिः। झटिति भवता किं वक्तव्यं? भोः परमाणोः परमाणुत्वादेव कारणं नास्ति। परमाणुः अत एव परमाणुः इत्युच्यते तस्य कारणं नास्ति इत्युक्ते तदप्यापादनीयमिति अनया एव व्याप्त्या। तत् आपादनप्रकारादिकं व्याख्यानादिषु वर्तते।
अहम् अधिकं बहु दूरं न गच्छामि, यतोहि तत्सर्वम् उच्यते चेत् एतत् परिष्कर्तव्यं। किमिदम् आपाद्यते, ननु किमिदम् आपाद्यते इति पृष्ट्वा व्याख्याकाराः अत्र लिखन्ति उपरि उपरि कथं योजनीयमिति। सर्वम् आपाद्य दूषणं कर्तव्यं। रूपादिमत्वेन लोके रूपादिमत्वं दृश्यते, कार्यत्वं दृश्यते। रूपादिमत् यत् दृश्यते तत् कार्यम् इत्येव लोके दृश्यते। तदनुसारेण आपादनं कर्तव्यं, तस्यापि कारणं स्यात् इति। अनवस्था स्यात् इत्युक्ते अनवस्था स्यात् किं कुर्मः, अनवस्थापि स्यादेव, सोऽपि अन्यो दोषः इत्येव खलु भविष्यति। अनवस्था भयात् क्वचित् अवस्थानं क्रियते इत्युक्ते लोकदृष्टभङ्गः कृतः। सम्यक्, तर्हि अनवस्थां बिभेति, त्वम् अनवस्थां बिभेषि, अनवस्था भयात् क्वचित् अवस्थानं क्रियते इत्येव खलु। तर्हि दृष्टविरोधम् अङ्गीकृत्यापि कस्यचित् अन्यस्य दोषस्य परिहाराय किञ्चित् सङ्कोचः क्रियते, नियमस्य, सर्वस्यापि नियमस्य सङ्कोचः क्रियते इति अङ्गीकर्तव्यम्। अङ्गीकृतं वा, अलं मम सन्तोषः जातः, पर्याप्तं, तावदेव। तदपेक्षया अत्र वादप्रतिवादस्य विषयो नास्ति। परन्तु आपादनं कथं कर्तव्यं नाम एवमेव, परमाणोरपि किञ्चित् कारणम् अवश्यं स्यात्। एवं यदि विचार्यमाणे रूपादिमत् यद्यत् सर्वं कार्यं खलु दृश्यते, दृश्येषु पश्यतु, यद् दृश्यते तत्र रूपादिमदस्ति, रूपादिमदस्ति, एतत् सर्वं कल्पनं पश्चात्। महत्त्वमस्ति चेत् किं, तेन किं महत्त्वमस्ति वा, नास्ति। महत्त्वं नास्ति इत्यपि कुतः कल्प्यते, तस्य नित्यत्वं संरक्षणीयमिति कृत्वा नित्यत्वं प्रथमतः निश्चित्य महत्त्वं स्यात् चेत् नित्यं न स्यात्, अहं महत्त्वं नास्ति, एवमेव खलु कल्पनं, निरङ्कुशकल्पनं तथैव। एवं लोके दृष्टत्वात् पश्यतु, परममहत्त्वं तद्, अवान्तरमहत्त्वं मध्यमपरिमाणम् अस्ति चेत् अनित्यत्वमेव। अतः यत् नित्यम् इति स्वीकर्तव्यं तस्य मध्यमपरिमाणं वारयन्ति। सम्यगेव वारयतु, भवदीयं दर्शनं तथैव अस्तु, मम विरोधो नास्ति। दृष्टानुसारिणी कल्पना एव मया क्रियते इति मम उक्त्वा मया सह अस्माभिः सह कलहार्थं न आगन्तव्यं, तावदेव। ज्ञातं खलु, एतदर्थमेव भाष्यं। परमकारणापेक्षया स्थूलत्वम् अनित्यत्वं च तेषाम् अभिप्रेतविपरीतमापद्येत इत्यर्थः। कुतः, एवं लोके दृष्टत्वात्, यद्धि लोके रूपादिमद्वस्तु तत् स्वकारणापेक्षया स्थूलम् अनित्यं च दृष्टं, तद्यथा पटस्तन्तून् अपेक्ष्य स्थूलः अनित्यश्च भवति, तन्तवश्च अंशून् अपेक्ष्य स्थूलाः अनित्याश्च भवन्ति, तथा च अमी परमाणवः रूपादिमन्तः तैरभ्युपगम्यन्ते, तस्मात् तेऽपि कारणवन्तः तदपेक्षया स्थूलाः अनित्याश्च प्राप्नुवन्ति। अत्र उक्तं कारणवन्तः परमाणवः, प्रथमतः परमाणूनां कारणवत्वं स्यात् इति आपादनीयं। भाष्यकाराः किं कुर्वन्ति, रूपादिमत्वादेव कारणवत्वं प्राप्तं, कारणवत्वं प्राप्तं वा, तर्हि कारणापेक्षया अनित्याः स्थूलाश्च भविष्यन्ति, स्थूलाश्च भविष्यन्ति। एवञ्च रूपादिमत्वं दृष्ट्वा प्रयोज्यप्रयोजको भावो मास्तु, रूपादिमत् यद्यद् रूपादिमत् तत्तत् सकारणम् इत्यत्र किं कः प्रयोज्यप्रयोजकभावः इति न प्रष्टव्यं। लोके दृश्यते खलु व्याप्तिः, अव्यभिचरिता व्याप्तिरस्ति, तत्र व्यभिचारशङ्कायामेव खलु प्रयोज्यप्रयोजकभावः वक्तव्यः, ज्ञायते खलु। व्यभिचारशङ्का वर्तते चेदेव प्रयोज्यप्रयोजकभावः प्रष्टव्यः, नो चेत् न। अयं वृक्षः कपिसंयोगी एतद्वृक्षत्वात् तत्र कः प्रयोज्यप्रयोजकभावः, व्याप्तिः सम्यक् एव खलु, सद्धेतुः सः। व्याप्तौ व्यभिचारः शङ्कितुं शक्यते वा, तद्व्यक्तित्वं यदा हेतुः क्रियते तस्मिन्नेव वृक्षे साध्यते अयं वृक्षः इति एकव्यक्तिपक्षकस्थलं कपिसंयोगी इति साध्यम्। एतद्वृक्षत्वात् इत्युक्ते एतद्वृक्षत्वमस्ति इति कृत्वा कपिसंयोगो भवेत् इति कोऽर्थः इति पृष्टे, एतद्वृक्षत्वमस्ति इति कृत्वा कपिसंयोगेन भवितव्यमिति व्याप्तिरस्ति वा। भोः, अस्मिन् वृक्षे एव साध्यते, यो यः वृक्षः इति व्याप्तिरपेक्षते वा। एतद्वृक्षत्वं खलु हेतुः, एतद्वृक्षत्वम् एतद्वृक्षे एव अस्ति, एतद्वृक्षे सर्वदा कपिसंयोगः अस्ति इति साध्यते वा, न। कपिसंयोगः अस्ति तावदेव, सर्वदा कपिसंयोगी इत्युक्ते क्लेशो भवति। किमर्थं मया उदाहरणं नाम,
तत्र व्यभिचारशङ्कायाः एव अवकाशो नास्ति। तस्मात् प्रयोज्यप्रयोजकभावो न भवता अन्वेषणीयः। सद्धेतुः तावदेव अन्यत् तत्र विचारे एव नास्ति। का व्याप्तिः भज्यते? यत्र यत्र रूपादिमत्वं रूपस्पर्शादिमत्वं तस्य अनित्यत्वम् अकिञ्चित् कारणवत्वम् अतएव अनित्यत्वं किञ्चित् कारणजन्यत्वम् अतएव अनित्यत्वम् इति व्याप्तिः कुत्र भग्ना? परमाणु। सः न सिद्धः एतावता। सः न सिद्धः तत्र व्यभिचारो न वक्तव्यः। तत्रैव आपाद्यते मया। परमाणुरपि तस्तु रूपादिमत्वेन अनित्यत्वम् इति किञ्चित् कारणजन्यत्वम् अस्तु। किञ्चित् कारणजन्यत्वम् अङ्गीक्रियते चेत् तदपेक्षया स्थूलत्वम् अनित्यत्वं च अस्तु। कः प्रतिरोधः? किमपि नास्ति। अनवस्थाभयात् मया क्वचित् अवस्थापनीयं। तत्र तूष्णीं भवितव्यं भवता न पृष्टव्यम् इत्येव। सम्यक्। तदेव इदं सूत्रवाक्यं सर्वदा मनसि स्थापनीयं। किमर्थम्? अन्यथा भाष्यकाराः आपादतः किमपि खण्डयित्वा अग्रे धावन्ति इति अनादरप्रतीतिः स्यात्। तथा न, लक्ष्यं भिन्नं वर्तते। इदानीम् अवगन्तव्यं। तद्यथा पटस्तन्तूनपेक्ष्य स्थूलः अनित्यश्च भवति, तन्तवश्च अंशूनपेक्ष्य स्थूलाः अनित्याश्च भवन्ति, तथा च अमी परमाणवः रूपादिमन्तस्तैरभ्युपगम्यन्ते, तस्मात् तेऽपि कारणवन्तः। प्रथमतः रूपादिमत्वात् सकारणकाः इति एकम् आपादनं। सकारणकत्वे सति कारणापेक्षया स्थूलाः अनित्याश्च प्राप्नुवन्ति। तच्च नित्यत्वे इदं जातं। यच्च नित्यत्वे कारणं तैरुक्तं सदकारणवन्नित्यम् इति। सदकारणवन्नित्यं यद् अकारणकं कारणशून्यं नित्यत्वसाधको हेतुः सत्त्वे सति अकारणपूर्वकत्वं कारणपूर्वकत्वाभावः कारणशून्यत्वं सत्त्वे सति कारणशून्यत्वं नित्यत्वे प्रयोजकं। सम्यक् वा? सत्त्वे सति नाम भावत्वे सति इत्यर्थः। अभावव्यावृत्त्यर्थम्। अतएव भावत्वं निवेशितं खलु। भावत्वं यत्र यत्र सत्त्वे सति भावत्वं न, भावत्वे सति कारणगुणपूर्वकत्वं कारणवत्वमात्रं पर्याप्तं खलु। अत्र सत्त्वं भावत्वं प्रागभावनिरासार्थं प्रागभावस्य निरासार्थम् इति रत्नप्रभायामस्ति। सत्त्वं भावत्वं प्रागभावनिरासार्थं कारणवत् प्रागभावः कारणवान् वा? कारणवत्वे सति कारणवत् प्रागभावस्य किं कारणं? किमपि कारणं नास्ति। कारणवत् अकारणवत् अकारणवत् सत्यं। मया अन्यथा चिन्तितं कारणशून्यम् इति अर्थः। यत् कारणशून्यं तन्नित्यम् इत्युच्यते चेत् प्रागभावस्य नित्यत्वं स्यात्। तद्वारणाय भावत्वं निवेशितं, कोऽपि क्लेशो नास्ति इति। इदमेव नित्यत्वे प्रयोजकम् इत्युक्तं। तदप्येवं एवं सति अणुषु न सम्भवति। अत्यन्ताभावस्य अनित्यः इति वक्तव्यं। न, इदमेव नित्यत्वे प्रयोजकमिति नोक्तम्। इदं वर्तते चेत् नित्यं भवति तावदेव। यत्र यत्र नित्यत्वं तत्र तत्र एतद्धर्मः अपेक्षते इति नास्ति। यत्र यत्र एतद्धर्मः अस्ति तत्र नित्यत्वमस्ति तावदेव। भावत्वे सति कारणशून्यत्वं। एवं कारणशून्यत्वमात्रोक्तौ प्रागभावे व्यभिचारः, भावत्वमात्रोक्तौ घटादौ व्यभिचारः। अतः दलद्वयं निवेशितं तावदेव। अन्यदपि नित्यत्वे प्रयोजकं भवतु। इदमपि एकं प्रयोजकं सदकारणवन् नित्यम् इति। तदप्येवं सति अणुषु न सम्भवति। कुतः? उक्तेन प्रकारेण अणूनामपि कारणवत्वोपपत्तेः कारणवत्वस्य आपादनीयत्वात् मया
रूपादिमत्वेन सकारणत्वम् आपाद्यते आपाद्यैव अहं पृच्छामि इति यदपि नित्यत्वे द्वितीयं कारणमुक्तम् अनित्यमिति च विशेषतप्रतिषेधाभावः इति पश्यन्तु नित्यत्वे अन्यदपि एकं प्रयोजकम् इदमेकं प्रयोजकम् अन्यदपि एकं प्रयोजकं नित्यत्वे द्वितीयं कारणमुक्तम् अनित्यमिति च विशेषतप्रतिषेधाभावः इति सर्वं वैशेषिकसूत्रं विशेषतप्रतिषेधभावः इति पाठः समीचीनः अनित्यमिति च विशेषतप्रतिषेधभावः इति कुतः पश्यामः श्रूयताम् अनित्यमिति च विशेषतप्रतिषेधभावः इति तदपि न अवश्यं परमाणूनां नित्यत्वं साधयति असति हि यस्मिन् कस्मिंश्चित् अनित्ये वस्तुनि नित्यशब्देन नञः समासो नोपपद्यते इदं किम् उच्यते ज्ञायते वा अनित्यमिति च विशेषतप्रतिषेधभावः अनेन कस्यचित् नित्यत्वं लभ्यते इति कोऽर्थः घटादिषु वयम् अनित्यम् इति नित्यत्वप्रतिषेधं कुर्मः खलु घटः नित्यो न इति घटादौ नित्यत्वप्रतिषेधं वयं कुर्मः अयञ्च नित्यत्वप्रतिषेधः कदा स्यात् क्वचित् नित्यत्वस्य प्रसक्तौ सत्यामेव स्यात् इत्युक्ते घटः नित्यो न इत्युक्ते किं कपालं नित्यं वा न कपालमपि नित्यं न तर्हि तदस्य अवयवः नित्यो वा न तस्यापि अवयवो नित्यो न एवं रीत्या कश्चित् अवयवः अन्ततो गत्वा नित्यः अपेक्षते इति तर्हि अन्ततो गत्वा नित्यत्वेन क्वचित् अवयवे परममूलावयवः कश्चन कल्पनीयः यत्र नित्यत्वं वस्तुगत्या प्रसिद्धं भवेत् तच्च नित्यत्वम् अवयविषु निराक्रियते एवञ्च अवयविषु नित्यत्वप्रतिषेधः अवयवे नित्यत्वं गमयति इति एकः न्यायः तत् स्वावयवे स्वसाक्षादवयवे नित्यत्वं यदि न सिद्ध्येत् तर्हि मूलावयवे नित्यत्वं ग्राहयिष्यति इति एकः तर्कः अवगतं खलु इदमेव सूत्रस्य विवक्षितम् अनित्यमिति च विशेषतप्रतिषेधभावः अनित्यमिति विशेषतः यः प्रतिषेधः घटादिषु वर्तते सः प्रतिषेधः क्वचित् मूलावयवे नित्यत्वस्य ग्राहको भवति एवञ्च एवमेव सम्यगेव पर्याप्तम् इत्येव तदेव खण्डनं क्रियते परन्तु वैशेषिक मया तु प्रथमतः सूत्राभिप्रायः उक्तः क्वचित् नित्यत्वप्रतिषेधाय क्वचित् नित्यत्वम् अपेक्षते क्वचित् विद्यमानमेव अन्यत्र प्रतिषिध्यते इति न्यायात् परन्तु आकाशादिषु पर्याप्तम् आत्मनि आकाशे परन्तु स्व अवयवे एव नित्यत्वम् अपेक्षते इति मत्वा इदं सूत्रम् एवमेव तावदेव तदपेक्षया अग्रे न विवक्षितं नास्ति अनित्यमिति च विशेषतप्रतिषेधभावः इति तदपि न अवश्यं परमाणूनां नित्यत्वं साधयति कुतः असति हि यस्मिन् कस्मिंश्चित् नित्ये वस्तुनि नित्यशब्देन नञः समासो नोपपद्यते न पुनः परमाणुनित्यत्वमेव अपेक्षते बोधुक्तमेव तच्च असति हि यस्मिन् कस्मिंश्चित् नित्ये वस्तुनि नित्यं वस्तु क्वापि यत्किमपि नास्ति इति मन्यतां तर्हि नित्यशब्देन नञः समासो नोपपद्यते न नित्यम् इति न वक्तुं शक्यते सम्यगेव एतदर्थं परमाणोरेव नित्यत्वम् अपेक्षते इत्यस्ति वा नास्ति न पुनः परमाणुनित्यत्वमेव अपेक्षते तच्च अस्ति एव नित्यं परमकारणं ब्रह्मनित्यम् इत्युच्यतां मां स्वमतमादाय उक्तं तन्मतमादाय वक्तव्यं चेत् आकाशादिकं नित्यम् इत्यस्तु पर्याप्तं मया मां यदि पृच्छति भवान् यद्यहं पृष्टः ब्रह्मनित्यम् इति वदिष्यामि इति न च शब्दार्थव्यवहारमात्रेण कस्यचित् अर्थस्य प्रसिद्धिर्भवति प्रमाणान्तरसिद्धयोः शब्दार्थयोर्व्यवहारावतारात् वस्तुगत्या अयं न्यायोपि सम्यक् न इत्युच्यते शब्दार्थव्यवहारमात्रेण कश्चित् पदार्थः सिद्ध्यति इति नास्ति शशशृङ्गं नास्ति इति प्रतिषेधः क्रियते खलु इति कृत्वा शशशृङ्गेण क्वचित् भवितव्यम् इति अस्ति वा एवं नास्ति तत्र शब्दार्थव्यवहारदर्शनमात्रेण तत्र
नैयायिकरीत्या तु शशृङ्गं नास्ति इति प्रतिषेधस्थले अपेक्षते क्वचित् प्रमितमेव अन्यत्र प्रतिषिध्यते इति नैयायिकानां न्यायः। तदादाय नैयायिकेन वक्तुं शक्यते। अत एव शशशृङ्गं नास्ति इत्यत्र शशशृङ्गम् इति अखण्डपदार्थस्य निषेधो न, किन्तु शशः प्रसिद्धः, शृङ्गं च प्रसिद्धं। शशे शृङ्गं नास्ति, शशे शृङ्गसम्बन्धः प्रतिषिध्यते, शृङ्गे वा शशसम्बन्धः प्रतिषिध्यते इत्येव वक्तव्यमिति सः ब्रूयात्। सः तदेव तत्र पुनः प्रष्टव्यं, तदेव सम्बन्धांशे नापेक्षते इति। दृष्टं नियमं परित्यजति, तावदेव दृष्टं नियमं परित्यजति। अथवा सम्बन्धोऽपि अन्यत्र प्रसिद्धः एव प्रतिषिध्यते इति वक्तव्यं। तर्हि किं प्रतिषिध्यते? सम्बन्धोऽपि अन्यत्र प्रसिद्धः, तर्हि सम्बन्धस्य सम्बन्धः नास्ति इति वक्तव्यं। सम्बन्धस्य सम्बन्धस्तु न प्रतीयते, सम्बन्धः एव प्रतीयते, सम्बन्धस्य सम्बन्धो न प्रतीयते। ज्ञायते वा? शुक्तौ रजतं नेदं रजतम् इति प्रतिषेधः क्रियते। अन्यथा ख्यातिवादी किं वदेत्? शुक्तौ इदं पद शुक्तौ इति न वक्तव्यम्। इदं पदार्थे रजतं, इदं पदार्थे तादात्म्येन प्रसक्तं रजतं प्रतिषिध्यते। कुत्रत्यमिदं रजतम्? अन्यत्र विद्यमानं, तर्हि अन्यत्र प्रमितं रजतम् अत्र नास्ति इति प्रतिषिध्यते। तर्हि किम् आरोप्यते अत्र? संसर्गः इति वक्तव्यं। रजतस्य यत् तादात्म्यं तदेव आरोप्यते। यतः रजतं न आरोप्यते, अन्यत्र प्रसिद्धं खलु, तर्हि संसर्गः आरोप्यते इति वक्तव्यं। तर्हि संसर्गोऽपि अन्यत्र प्रसिद्धः एव अत्र प्रतिषिध्यते इत्यस्तु। तादात्म्यमपि अन्यत्र प्रसिद्धं प्रतिषिध्यते इत्यस्तु। तर्हि तादात्म्यस्य यः सम्बन्धः, सम्बन्धस्य सम्बन्धः स तु नात्र भासते। एवञ्च भासमानम् अन्यत्र प्रसिद्धमेव प्रतिषिध्यते। यत् प्रतिषिध्यते तत् भासमानं खलु, तत्सर्वम् अन्यत्र प्रसिद्धमेव इति अन्यथा ख्यातिवादः। तर्हि अन्यत्र प्रमितस्यैव अन्यत्र निषेधः इति तस्य मतं वर्तते। इदम् अस्माकं सम्मतं न। कुतः? कल्पनायां गौरवमस्ति। अन्यत्र प्रमितस्य निषेधः इति न आवश्यकं, प्रतीतस्य निषेधः इति पर्याप्तं। प्रतीतत्वापेक्षया प्रमितत्वं गुरुभूतं। प्रतीतस्य निषेधः अन्यत्र इत्यपि नापेक्षते। प्रतीतस्य निषेधः, प्रतीतिं विना निषेधस्तु व्यर्थः स्यात्, परन्तु प्रतीतस्य निषेधः इति पर्याप्तम्। अन्यत्र इत्यपि अधिकं, प्रमितस्य इत्यपि अधिकम्। अतः तत् विमृश्य त्यक्तव्यं, तावदेव। स च न प्रतीयते। यत् प्रतीयते तत्सर्वम् अन्यत्र प्रमितमेव। अस्तु। न च शब्दार्थव्यवहारमात्रेण कस्यचित् अर्थस्य सिद्धिर्भवति। शब्दार्थव्यवहारो वर्तते इत्येतावता, व्यवहारो वर्तते इत्येतावता अर्थो वर्तते इति न निर्णेतुं शक्यते। प्रमाणान्तरसिद्धयोः शब्दार्थव्यवहारावतारात्। यतोहि पश्यतु, अर्थव्यवहारस्तु प्रथमतः शब्दव्यवहाराय पदार्थसिद्धिरपेक्षते। प्रमाणान्तरसिद्धयोः, प्रमाणेन सिद्धमादाय शब्दव्यवहारः क्रियते इति वक्तव्यं। प्रमाणान्तरसिद्धयोः शब्दार्थव्यवहार अवतारात् प्रमाणान्तरेण सिद्धत्वात् शब्दार्थव्यवहारः सम्भवति इत्येव वक्तव्यं। शब्दार्थव्यवहारो वर्तते इति कृत्वा प्रमाणान्तरेण सिद्ध्यति इति न भवति। वस्तुगत्या अन्यथानुपत्तिरुक्ता, अत्र तदेव प्रतिषेद्धव्यं। किमुक्तं? प्रमाणान्तरसिद्धयोः शब्दार्थव्यवहारे उपयोगः क्रियते। शब्दार्थव्यवहारे एव प्रमाणमिति न वक्तव्यमिति। शब्दार्थव्यवहारे एव प्रमाणम् इति न वक्तव्यम्। इदं तु अस्माभिः वक्तुं शक्यते। शब्देन कस्यचित् अर्थस्य व्यवहारः अस्ति चेत्, शब्दार्थव्यवहारो नाम शब्देन क्रियमाणः अर्थव्यवहारः इत्येव। सः व्यवहारः अस्ति चेत् स पदार्थः भवेत् इति सम्भावना भवति, तावदेव। ज्ञायते खलु? भवेदेव इति निश्चेतुं न शक्यते। प्रमाणम् अन्यद् वक्तव्यं। प्रमाणमस्ति वा इति परीक्षा क्रियताम्।
प्रमाणमस्ति चेत् प्रामाणिको व्यवहारः इति स्वीक्रियताम्। यदि प्रमाणं नास्ति तर्हि प्रामाणिकव्यवहारो न इति उच्यतां, तावदेव। एवञ्च न भवति इति न, भ्रान्त्यापि व्यवहाराः भवन्ति, भ्रान्त्यापि अनेकविधाः व्यवहाराः भवन्ति। व्यवहारस्तु न नियन्तुं शक्यते। व्यवहारो वर्तते इत्येतावता अर्थेन भवितव्यमिति नियमो नास्ति, परन्तु प्रमाणेन अर्थं निश्चित्य खलु प्रायेण लोके व्यवहारः प्रामाणिकानामिति मत्वा व्यवहारं दृष्ट्वा अर्थसत्त्वं सम्भाव्यते। प्रमाणपरीक्षा क्रियतां, प्रमाणपरीक्षायां नास्ति इति निर्णीते नास्ति एव। एवञ्च शब्दव्यवहार एव प्रमाणमिति न वक्तव्यं। शब्दव्यवहारस्तु प्रमाणेन वस्तुसिद्धिं सम्भावयति, तावदेव। प्रमाणं पृथगेव अन्वेषणीयम् इत्यर्थः। यद्यपि नित्यत्वे तृतीयं कारणम् उक्तम् अविद्या च इति। तृतीयं कारणम् अविद्या च सूत्रं, वैशेषिकसूत्रम्। अविद्या च अविद्या इति शब्दः आगतः। प्राचीनकाले एवमेव सूत्रं कुर्वन्ति। पदार्थानां नित्यत्वे, परमाणोः नित्यत्वे अविद्या एव कारणम्। अविद्या नाम कोऽर्थः? पश्यन्तु, लिखन्ति इति तद् यद्येवं विव्रियते। अविद्या इत्यस्य अर्थः कथं विव्रियते सूत्रस्य? सतां परिदृश्यमानकार्याणां कारणानां प्रत्यक्षेण अग्रहणम् अविद्या इति। परिदृश्यमानानां कार्याणां कारणं प्रत्यक्षेण दृश्यते वा? दृश्यते चेत् सकारणत्वम् अङ्गीक्रियताम्। परमाणोः कारणं नैव दृश्यते, अविद्या न प्रतीयते इति। प्रत्यक्षेण परमाणोः किमपि कारणं प्रतीयते वा? उपादानकारणं न प्रतीयते खलु, तर्हि अकारणकं। यस्य कारणं प्रतीयते तत् सकारणं, यस्य कारणं न प्रतीयते तद् अकारणम् इति। अविद्या इति सूत्रस्य अर्थः। परिदृश्यमानकार्याणां कारणानां प्रत्यक्षेण अग्रहणम् इति अस्ति। पश्यामः, तदेव परिदृश्यमानकार्याणां लोके तथा प्रथमतः व्याप्तिर्ग्राह्या। कार्याणि परिदृश्यन्ते। परिदृश्यमानकार्याणां कारणानां तत्र अभेदेन अन्वयो न। परिदृश्यमानकार्याणां यानि कारणानि तेषां कारणानां प्रत्यक्षेण अग्रहणम् इत्युक्ते कार्यमात्रं परिदृश्यते, तस्य कारणं न परिदृश्यते चेत् परिदृश्यमानकार्याणां कारणानां प्रत्यक्षेण अग्रहणं, कारणानां प्रत्यक्षेण ग्रहणं नास्ति। इयमेव अविद्या इति। ततः इदं वैशेषिकेण कथं विवक्षितमिति पुनः द्रष्टव्यं किञ्चित्। आपादनम् अवगम्यते। एतदादाय भाष्यकारे किम् उच्यते? तर्हि परिदृश्यमानकार्याणां कारणानां परिदृश्यमानं कार्यं सम्यक् मया तथा अवगतम्। अत्र सूत्रार्थवर्णनम् एवं क्रियते चेत् कश्चित् क्लेशो भवति वा इति। अस्तु, पश्यामः। विवक्षा तु एतावती एव। एवं यदि उच्यते तर्हि परमाणोः कारणं न दृश्यते इति कृत्वा परमाणुः अकारणकः इत्युच्यते चेत् द्विणुकस्यापि कारणं न दृश्यते, परमाणुः न दृश्यते खलु, प्रत्यक्षेण न दृश्यते इति कृत्वा तस्यापि अकारणकत्वं स्यात् इति कृत्वा नित्यत्वं स्यात् इति आपादनं कृतं। परन्तु एतावन्मात्रेण वैशेषिकं सूत्रं स्थितं वा इति मम तृप्तिर्नास्ति। पुनः पश्यामि। अग्रे पठामि इदानीं, पुनः आलोचनीयम्। अथ अद्रव्यत्वे सति इति विशेष्येत। अथ अद्रव्यत्वे सति, अत्रापि क्लेशः। अद्रव्यत्वे सति इत्यस्य अर्थः यथाश्रुतं न। अद्रव्यं नाम द्रव्यभिन्नम् इति खलु अर्थः प्रतीयते, द्रव्यभिन्नत्वे सति, परन्तु तथा अर्थो न।
अद्रव्यत्वे सति इत्युक्ते आरम्भकद्रव्यरहितत्वे सति इत्यर्थः। आरम्भकद्रव्यरहितत्वे सति इत्यर्थः। तर्हि इदानीं द्वणुके व्यभिचारो वारयितुं शक्यते। कुतः? द्वणुकस्य यद्यपि परिदृश्यमानकारणकत्वं नास्ति, परन्तु तद् वर्तते खलु, आरम्भकं कारणं वर्तते, परमाणुः तु नास्ति, आरम्भकं कारणं नास्ति इति कृत्वा परमाणोरेव नित्यत्वं न तु द्वणुकस्य इति उच्यते वा। अथ अद्रव्यत्वे सति इति विशेष्येत। तथापि अकारणवत्वमेव नित्यतानिमित्तम् आपद्येत। तर्हि अन्ततो गत्वा नित्यतायाः निमित्तं किमुक्तं स्यात्? कारणं न दृश्यते इति न, कारणं नास्ति इत्येतदेव। एवं खलु, कारणं यथाश्रुतम् एवं योजयामः, क्लेशो नास्ति। इतोपि कश्चित् निष्कर्षः कर्तव्यः इति भाति, तावदेव मम। विवक्षा तु अवगम्यते, विवक्षा एवं योजनीया। कारणं न दृश्यते इत्येतावता कस्यचित् पदार्थस्य नित्यत्वं यदि भवता स्वीक्रियेत, तर्हि द्वणुकस्यापि नित्यत्वं स्यात्, तस्य कारणं न दृश्यते। अतः एवं न वक्तव्यं कारणं दृश्यते वा न वा इति न, कारणम् अस्ति वा न वा इति द्रष्टव्यं। कारणं द्वणुकस्य कारणं न दृश्यते, परन्तु अस्ति परमाणुः। परमाणुस्तु कारणं नास्ति, अतः परमाणुः नित्यः, द्वणुकमनित्यम्। एवं व्यवस्था कर्तव्या। आपादनं सत्यं, तस्य तत्रैव आपादयितुं शक्यते। द्वणुके तद्भवतां शङ्का न युक्ता। कुतः? द्वणुके एव आपादयितुं शक्यते खलु। न भवता त्रिणुके एव इति शक्यते। न न तथा न, तथा न। इतः गम्यते, इतः गम्यते। त्रिणुके किमर्थम् आपादनं कर्तव्यं? द्वणुके एव शक्यते खलु इति भवता प्रष्टव्यमासीत्। द्वणुके एव कर्तव्यं। द्वणुके एव इदम् आपादनं सम्भवति चेत् त्रिणुकपर्यन्तं किमर्थं गमनमित्येव, एवमेव चिन्तनं। तस्मात् आपादनक्रमः अयमेव। तर्हि अन्ततो गत्वा किं फलितम् इत्युक्ते कारणं दृश्यते न वा इति न, कारणम् अस्ति वा न वा इति परीक्षणीयं। तर्हि सकारणकत्वम् अनित्यत्वे प्रयोजकम्, अकारणकत्वं नित्यत्वे प्रयोजकम् इत्येव आगतम् इति। अस्ति इति मत्वा खलु तेन समाधानं वक्तव्यं। दृश्यते न वा इति न, परमाणुः कारणं नास्ति, द्वणुकस्य कारणम् अस्ति। दृश्यते इति न, द्वणुकस्य कारणम् अस्ति परमाणुः, तस्मात् द्वणुकमनित्यं। परमाणुः कारणं नास्ति, तस्मात् परमाणुः नित्यः। एवमेवमेवं तदेव। इदं तृतीयं तत्र सूत्रं, वैशेषिकसूत्रम् अविद्या च इति। अथ अद्रव्यत्वे सति इति विशेष्येत। तथाप्यकारणवत्वमेव नित्यतानिमित्तम् आपद्येत। तस्य च प्रागेव उक्तत्वात् अविद्या च इति पुनरुक्तं स्यात्। तर्हि पूर्वमेव उक्तमिदं सदकारणवन्नित्यम् इति सूत्रेण उक्तं। यदि एवं सूत्रार्थवर्णनं क्रियते, तृतीयम् अविद्या च इति सूत्रम् अयुक्तमित्येव भाष्यकाराणां खण्डनं। यदि अविद्या च इति सूत्रं यथाश्रुतं व्याख्यायेत तर्हि अत्यन्तम् असम्यक्, असमीचीनं। कुतः? कारणं नोपलभ्यते, तस्मात् नित्यम् इति स्यात्। कारणं प्रत्यक्षेण नोपलभ्यते, तस्मात् नित्यं। नोपलभ्यते इति प्रत्यक्षेण उपलभ्यते वा अनुमानेन नोपलभ्यते वा? प्रत्यक्षेण नोपलभ्यते इत्यर्थः यदि उच्यते, तर्हि द्वणुकस्यापि कारणं प्रत्यक्षेण नोपलभ्यते इति कृत्वा द्वणुकं नित्यं स्यात्। इदमेव आपादनं, तत्र शङ्का नास्ति। तर्हि तेन वैशेषिकेण किं वक्तव्यं? तथा न, प्रत्यक्षेण नोपलभ्यते इत्येतावन्मात्रं न, कारणं केनापि प्रमाणेन नोपलभ्यते इति वक्तव्यं। प्रत्यक्षेण इति विशेषो मास्तु, केनापि प्रमाणेन कारणं नोपलभ्यते, कारणस्य अनुपलम्भात् इति वक्तव्यं। तथा च द्वणुकस्य कारणम् अनुमानेन उपलभ्यते परमाणुः, परमाणोः कारणम् अनुमानेनापि नोपलभ्यते, तस्मात् परमाणुः नित्यः इति। सम्यगेव। इदानीं केनचित् प्रमाणेन कारणं सिद्ध्यति वा न वा इति भवता परीक्षा क्रियते। कारणं न सिद्ध्यति अथवा सिद्ध्यति इति निर्णयः क्रियते। द्वणुकस्य कारणम् अनुमानेन सिद्ध्यति, तस्मात् द्वणुकम् अनित्यं। परमाणोः कारणम् अनुमानेनापि न सिद्ध्यति, तस्मात् परमाणुः नित्यः इति खलु व्यवस्था जाता।
सम्यक् अनुमानेनापि न सिद्ध्यति इति कुतः अनवस्थाभयात् अनुमानं तत्र न प्रवर्तते इति कृत्वा अनुमानेनापि न सिद्ध्यति तस्मात् परमाणुः नित्यः इति भवता वक्तव्यम् अयमेव वादक्रमः अनुसरणीयः इदानीं किं जातम् अन्ततो गत्वा भवता किम् उक्तं यस्य कारणं नास्ति तन्नित्यम् इत्येव खलु उक्तं भवति तर्हि इदं पुनरुक्तं भवति कुतः सदकारणवन्नित्यम् इति पूर्वं सूत्रं वर्तते तर्हि सूत्रत्रयं किमर्थं तृतीयेन सूत्रेणापि इदमेव उक्तमिति स्यात् तर्हि किं कर्तव्यं तृतीयस्य सूत्रस्य पौनरुक्त्यवारणाय तत्र परिष्कारं विना आपाततः एव अर्थो वक्तव्यः अन्यथा पौनरुक्त्यं स्यात् अविद्या इत्युक्ते विद्याभावः ज्ञानाभावः अज्ञानम् इत्यर्थः तत्र प्रत्यक्षेण न ज्ञायते इत्यर्थो वक्तव्यः अन्यथा प्रथमसूत्रेण पौनरुक्त्यम् इति दोषः यदि पौनरुक्त्यं वारणीयं तर्हि प्रत्यक्षेण नोपलभ्यते इति अर्थः वक्तव्यः तथा उच्यते चेत् द्वणुकस्यापि नित्यत्वं स्यात् विषयः अयमेव एवमेव अस्तु इदानीं तदपेक्षया पश्चात् व्याख्यानेषु द्रष्टुं शक्यते इति पुनरुक्तं स्यात् अथापि इदा पुनः प्रकारान्तरेण अविद्या च इत्यस्य व्याख्यानं सूत्रस्य अथापि कारणविभागात् कारणविनाशाच्च अन्यस्य तृतीयस्य विनाशहेतोः असम्भवः अविद्या अविद्या इति सूत्रस्य पुनः अन्यः अर्थः कारणविभागात् कारणविनाशाच्च अन्यस्य तृतीयस्य विनाशहेतोरसम्भवः अविद्या पश्यतु कस्यचित् पदार्थस्य नित्यत्वे किं तन्त्रं किं प्रयोजकमिति खलु विचारः विनाशकहेतोः अभावः यस्य विनाशको हेतुर्नोपलभ्यते तन्नित्यम् इत्यर्थः नोपलभ्यते अविद्या अविद्या नाम न ज्ञायते इत्यर्थः आकाशस्य नित्यत्वं कुतः विनाशको हेतुः न ज्ञायते प्रमाणेनापि नोपलभ्यते एवञ्च प्रमाणेनापि यः अनुपलम्भः स एव अत्र अविद्या इति शब्देन उच्यते कस्य अनुपलम्भः विनाशकहेतोरनुपलम्भः विनाशको हेतुर्यस्य नोपलभ्यते प्रमाणेनापि नोपलभ्यते सः नित्यः इति सूत्रार्थो वक्तव्यः अथापि कारणविभागात् कारणविनाशाच्च अन्यस्य पश्यन्तु कार्यस्य नाशे हेतुद्वयं लोके प्रसक्तं कारणविभागः द्रव्यविषये चिन्त्यते सर्वं द्रव्यविषये एव अयं विचारः कारणस्य विभागे सति असमवायिकारणसंयोगनाशेन द्रव्यं नश्यति तर्हि कारणस्य विभागः असमवायिकारणसंयोगनाशद्वारा विनाशं करोति इति अयं द्रव्यनाशस्य एको हेतुः अन्यः हेतुः कः कारणविनाशः समवायिकारणनाशः एवञ्च अन्ततो गत्वा समवायिकारणनाशात् असमवायिकारणनाशाच्च कार्यनाशः इति द्वयथा खलु द्रव्यनाशस्य हेतुः चिन्त्यते एतद्वयमपि यत्र न भवति तत्र नित्यत्वम् इति एवञ्च कारणविभागो वा कारणनाशो वा यत्र नोपलभ्यते अयमेव अनुपलम्भः अविद्या इत्यनेन उक्तम् इदमेव परमाणोर्नित्यत्वे कारणम् इदमेव अत्र अविद्यासूत्रेण उच्यते इदानीं पौनरुक्त्यं नास्ति इति मन्यते अथापि कारणविभागात् कारणविनाशाच्च अन्यस्य तृतीयस्य विनाशहेतोरसम्भवः अविद्या स्पष्टं सा परमाणूनां नित्यत्वं ख्यापयति इति व्याख्यायेत अविद्या च इति सूत्रं यदि एवं त्वया व्याख्यायेत न अवश्यं विनश्यद्वस्तु द्वाभ्यामेव हेतुभ्यां विनष्टुं तत्र उच्यते खण्डनं क्रियते भोः विनश्यद्वस्तु द्वाभ्यामेव हेतुभ्यां विनष्टुमर्हति विनष्टुमिति अपेक्षते इति भाति विनष्टुमित्येव अस्ति वा विनष्टुम् इति भवेदिति मम अस्तु न विनष्टुं नङ्क्ष्यति इत्यस्ति पश्यामः विनष्टुमर्हति इति नियमोऽस्ति तत्र एवं द्वाभ्यामेव कारणाभ्यां विनश्यति नियमोऽस्ति वा संयोगसचिवे ह्यनेकस्मिंश्च द्रव्ये द्रव्यान्तरस्य आरम्भके अभ्युपगम्यमाने एतदेवं स्यात् तत्र भवदीयप्रक्रियानुसारेण एवं भवदीयप्रक्रियायां परमाणुद्वय नाम द्रव्यद्वयसंयोगः तृतीयस्य कारणम् एवञ्च असमवायिकारणं समवायिकारणम् इत्येवं रूपेण व्यवस्थां कृत्वा एवम् उच्यते भवता एतत् शास्त्रान्तरसंवादो नास्ति अस्य
भवदीयप्रक्रियानुसारेण उक्तं सम्यक् मया चोद्यं न क्रियते परन्तु अन्यैः सह विवादे केवलं स्वकीयमतसिद्धमादाय विवदितुं न शक्यते अयमपि विवेकः आवश्यकः एतदेवं स्यात् यदा तु अपास्तविशेषं सामान्यात्मकं कारणं विशेषवदवस्थान्तरम् आपद्यमानम् आरम्भकम् अभ्युपगम्यते इत्युक्ते परिणामवादः स्वीक्रियते परिणामवादी साङ्ख्यः किं वदति एवं न वदति असमवायिकारणनाशः असमवायिकारणमिति कारणमेव नास्ति विशिष्य नोच्यते तर्हि किम् उच्यते यदा तु अपास्तविशेषं सामान्यात्मकं कारणम् अपास्तविशेषं सामान्यात्मकं कारणं नाम मृद इति स्वीक्रियतां मृदि कम्बुग्रीवादिविशेषाः न सन्ति घटस्य ये विशेषाः ते सर्वे अपास्ताः अविद्यमानाः भवन्ति मृदि तर्हि अपास्तविशेषं सामान्यात्मकं कारणं सामान्यात्मकं नाम कोऽर्थः सा एव मृत् घटस्यापि कारणं शरावस्यापि कारणम् अन्यस्यापि कारणम् इत्येवं बहूनां मृत्कार्याणां सामान्यकारणं तत् अपास्तसमस्तविशेषं कारणं अवस्थान्तरमापद्यमानम् आरम्भकमित्युच्यते केवलं तस्य अवस्थान्तरापत्तिरेव कार्यजननम् इति ये मन्यन्ते वादिनः साङ्ख्याः तदा मूर्त्यवस्थाविलयनेनापि विनाशः उपपद्यते तत्र घृतकाठिन्यविलयनेन घृतस्य काठिन्यविलयनं तर्हि द्रवीभावो जातः साङ्ख्यानां रीत्या इदं कार्योत्पत्तिरेव अवस्थान्तरं प्राप्तं मया बहुवारम् उक्तं पूर्वावस्था उत्तरावस्थां प्रति उपादानमित्येव तस्य मते यदि किञ्चित् अवस्थान्तरं प्राप्नोति तत्र कार्यकारणभावो वर्तते घृतं घनीभूतं द्रवीभूतस्य कारणम् इति उच्यते तैः एतत् सर्वं वर्तते तस्मात् घृतकाठिन्यविलयनवत् मूर्त्यवस्थाविलयनेनापि विनाशः उपपद्यते मूर्त्यवस्थाविलीना घृतस्य द्रवीभावे जाते किं जातं मूर्तित्वं मूर्त्यवस्था घनीभूतावस्था विलीना एतावदेव इदानीं घृतस्य नाशो जातः इति घृतस्य नाशो जातो नाम कोऽर्थः एकया रीत्या नाशो जातः इत्येव अयमपि एकः नाशः एव उपयोगशून्यता जाता इति न यादृशेण स्वरूपेण पूर्वं दृष्टं तन्नास्ति एतत् सर्वं विनाशः इति गण्यते साङ्ख्यैः तेजस्संयोगः तेजस्संयोगः अग्निसंयोगः अत्र तात्पर्यं किमित्युक्ते भवदीयप्रक्रियया अत्र एतावत् उक्त्वा भाष्यकारैः अग्रे गतं परन्तु किम् अस्माभिः किम् अवगन्तव्यं यस्य विनाशकारणं नास्ति तन्नित्यम् इत्युच्यते खलु इदं सम्यगेव परन्तु विनाशकारणम् इत्यनेन किं किं परिगण्यते इति वक्तव्यं तत्र एतावन्त्येव विनाशकारणानि इति कथं निश्चितम् इत्येवं मम तु प्रतीयते रूपादिमतां वस्तूनां किञ्चित् विनाशकारणं स्यादेव इति प्रतीयते लोके दृष्टत्वात् एतद् अन्ततो गत्वा मनसि वर्तते लोके रूपादिमन्तः पदार्थाः किञ्चित् विनाशकयोगिनः विनश्यन्ति इति दृष्टं तर्हि परमाणूनामपि रूपादिमत्वाङ्गीकारे स्यात् कश्चित् तस्यापि विनाशकः इत्येव मम प्रतीयते लोके दृष्टत्वात् मम प्रतीयते नाम लौकिकस्य मम लोकदृष्टां व्याप्तिम् अनुसरतः मम एवं प्रतीयते तर्हि तत्र नाशकं नास्ति इति कथम् अकस्मात् निर्णीयते भवदीयप्रक्रियानुसारेण किञ्चित् नाशकद्वयम् अङ्गीकृतं तद्वयं नास्ति इति निश्चित्य तदपि सिद्धवत्कृत्य परमाणोः नाशकं नास्ति इत्युच्यते तत् परैः सह संवादे सति तस्य उपयोगो न भवति तादृशवादस्य स्वगोष्ठ्यामेव तद् वक्तुं शक्यते साङ्ख्येन नाङ्गीक्रियते साङ्ख्येन नाङ्गीक्रियेत परं प्रति उपस्थापने एतादृशहेतूनाम् उपयोगो नास्ति इति आरम्भकारणवादरीत्या उच्यते इति वक्तव्यं वाक्यार्थः यदा उच्यते मया आरम्भकवादम् अङ्गीकृत्य किञ्चित् पुण्यस्यते इत्येव प्रतिज्ञा कर्तव्या अन्यथा न तिष्ठति तस्मात् रूपादिमत्वात् पश्यतु लिखन्ति तस्मात् रूपादिमत्वात् अभिप्रेतविपर्ययः परमाणूनां स्याद् अभिप्रेतविपर्ययः परमाणूनां
अभिप्रेतं यत् परमाणोः स्वरूपं नित्यत्वादिकं यादृशं स्वरूपं नित्यत्व आदिविशिष्टं यत् स्वरूपम् अभिप्रेतं तस्य विपर्ययः स्यात् तदपि सम्भाव्यते परमाणूनां तस्मादपि अनुपपन्नः परमाणुकारणवादः। एतत् सर्वं किमर्थम् इत्युक्ते स्वगोष्ठ्याम् उपविश्य कथनम् अन्यत् परैः सह विवादे सति एतादृशचोद्यानि भवन्ति तदा एव ज्ञायते मया दृष्टविपरीतकल्पना क्वचित् कुत्र कुत्र आश्रिता इति। बहुत्र आश्रीयमाणा भवत्येव लौकिकीं व्याप्तिं दृष्ट्वैव सर्वत्र तत्त्वव्यवस्थापनं क्रियते इति तु अभिमानमात्रम् इति बोधनीयं खलु। तस्मात् अस्माभिस्तर्हि सर्वं व्यवस्थाप्यते वा लौकिकीं युक्तिमादाय न व्यवस्थाप्यते। वेदान्तिना त्वया व्यवस्थाप्यते वा न वितण्डैव क्रियते मया वितण्डा एव। किमर्थम् इयं वितण्डा इत्युक्ते मम अभिमानो नास्ति अनिर्वचनीयवादी अस्मि अहं लोके सर्वं दृष्टानुसारेण व्यवस्थापयिष्यामि इति मम अभिमानो नास्ति। दृष्टानुसारेण व्यवस्थापयितुं शक्यते इति येषाम् अभिमानः तेषाम् अभिमानश्च भञ्जनीयः। किमर्थम् इत्युक्ते तेन अभिमानेन श्रुत्युक्तम् अनादरणीयम् इति उच्यते खलु तत्र सः वारणीयः। मया तु श्रुत्युक्तम् अनुस्रियते इति मम विशेषो वर्तते। लोकदृष्टानुसारेण सर्वं व्यवस्थाप्यते इति मयापि न शक्यते त्वयापि न शक्यते एवं खलु तदर्थम् उच्यते।